प्रार्थना और अधिकार में बहुत बड़ा फर्क होता है। जब आप हाथ जोड़कर सिर्फ मांगते हैं तो वो प्रार्थना है, लेकिन जब आप नवग्रहों, देवताओं और सिद्ध ऋषियों का आवाहन करके कहते हैं कि मेरे काम सिद्ध करो, तो वह महर्षि वेदव्यास का मंगल स्तोत्र बन जाता है। महर्षि वेदव्यास ने आज से हजारों वर्ष पूर्व यह स्तोत्र किसी को शांत करने के लिए नहीं, बल्कि कार्यों को बाध्य करके सिद्ध करने के लिए रचा था। इसकी हर पंक्ति एक ही गर्जना पर खत्म होती है, कुर्वन्तु वः पूर्ण मनोरथम सदा, अर्थात मेरे सभी मनोरथ पूर्ण करें। आज कर्म वेदिका पर हम इसी जागृत ऊर्जा का 11 बार अनुष्ठान करेंगे। सुबह घर की चौखट पार करने से पहले या किसी भी बड़े काम के लिए निकलने से पहले इस स्तोत्र का श्रवण करके आपके दिन पर सफलता की मुहर ये ब्रह्मांड लगाएगा। सबसे पहले सिर्फ 1 मिनट में इसका अचूक अर्थ समझें और फिर मेरे साथ इसके 11 बार के महापाठ से जुड़ें। महर्षि व्यास ने इस स्तोत्र में पूरे ब्रह्मांड की शक्तियों को एक ही धागे में पिरो दिया है। उन्होंने स्पष्ट लिखा है, सूर्य चंद्र से लेकर राहु केतु तक नवग्रह, इंद्र वरुण जैसे देव, वशिष्ठ विश्वामित्र जैसे महर्षि, गंगा यमुना जैसी पवित्र नदियां और सभी सिद्ध तीर्थ, ये सब मिलकर आपके मार्ग की हर बाधा को नष्ट करें और आपके मनोरथ पूर्ण करें। अंत में वे स्वयं इस बात पर मुहर लगाते हैं कि जो व्यक्ति यात्रा पर जाते समय, सुबह के समय या किसी विशेष राजकाज, सरकारी बड़े काम के लिए जाते समय इसे सुनता है, विजय केवल उसी की होती है। तो अपने मन में उस कार्य का स्मरण करें जिसे आप आज सिद्ध करना चाहते हैं। अपनी चेतना को जागृत करें और मेरे साथ इस सिद्ध मंगल स्तोत्र का 11 बार श्रवण करें। ॐ श्री गणेशाय नमः। ॐ परमात्मने नमः। अथ श्रीमङ्गलस्तोत्रम्। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः केदार पम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः केदारपम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः। केदार पम्पा सरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः। राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः। वाल्मीकि कुम्भोद्भव गर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मिणी। कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः। केदार पम्पा सरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गव सूर्यनन्दनः। राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः। वाल्मीकि कुम्भोद्भव गर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी, गौरी च लक्ष्मीश्च दितिश्च रुक्मणी, कूर्मो गजेन्द्रः सचराचराधरा, कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती, गोदावरी वेत्रवती च नर्मदा, सा चन्द्रभागा वरुणा त्वसी नदी, कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं, गया विमुक्ता बदरीवटेश्वरः, केदार पम्पा सरश्च नैमिषं, कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं, मणिः प्रदीपो वररत्नकाञ्चनं, सम्पूर्णकुम्भः सुहृतो हुताशनः, कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो, बुधो गुरुर्भार्गव सूर्यनन्दनः, राहुश्च केतुश्च परं नवग्रहा, कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना, स्त्रविक्रमो भानुसखश्चतुर्भुजः, गन्धर्वयक्षोरगसिद्धचारणः, कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा, शाकुन्तलेयो भरतो धनञ्जयः, रामत्रयं वैन्यबली युधिष्ठिरः, कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः, पाराशरो व्यासवसिष्ठभार्गवः, वाल्मीकि कुम्भोद्भव गर्गगौतमः, कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी, गौरी च लक्ष्मीश्च दितिश्च रुक्मणी, कूर्मो गजेन्द्रः सचराचराधरा, कुर्वन्तु वः पूर्णमनोरथं सदा। गंगा च क्षिप्रा यमुना सरस्वती, गोदावरी वेत्रवती च नर्मदा, सा चन्द्रभागा वरुणा त्वसी नदी, कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं, गया विमुक्ता बदरीवटेश्वरः, केदार पम्पा सरश्च नैमिषं, कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं, मणिः प्रदीपो वररत्नकाञ्चनं, सम्पूर्णकुम्भः सुहृतो हुताशनः, कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो, बुधो गुरुर्भार्गव सूर्यनन्दनः, राहुश्च केतुश्च परं नवग्रहा, कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना, स्त्रविक्रमो भानुसखश्चतुर्भुजः, गन्धर्वयक्षोरगसिद्धचारणः, कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा, शाकुन्तलेयो भरतो धनञ्जयः, रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः केदार पम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः वाल्मीकि कुम्भोद्भव गर्ग गौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मणी कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः केदार पम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः। वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मणी। कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः। केदारपम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं। सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः। राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः। वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मणी। कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः। केदारपम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं। सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। गणाधिपो भानुशशिधरासुतो बुधो गुरुर्भार्गवसूर्यनन्दनः। राहुश्च केतुश्च परं नवग्रहा कुर्वन्तु वः पूर्णमनोरथं सदा। उपेन्द्र इन्द्रो वरुणो हुताशना स्त्रविक्रमो भानुसखश्चतुर्भुजः। गन्धर्वयक्षोरगसिद्धचारणः कुर्वन्तु वः पूर्णमनोरथं सदा। नलो दधीचिः सगरः पुरुरवा शाकुन्तलेयो भरतो धनञ्जयः। रामत्रयं वैन्यबली युधिष्ठिरः कुर्वन्तु वः पूर्णमनोरथं सदा। मनुर्मरीचिर्भृगुदक्षनारदः पाराशरो व्यासवसिष्ठभार्गवः। वाल्मीकि कुम्भोद्भवगर्गगौतमः कुर्वन्तु वः पूर्णमनोरथं सदा। रम्भा शची सत्यवती च देवकी गौरी च लक्ष्मीश्च दितिश्च रुक्मणी। कूर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु वः पूर्णमनोरथं सदा। गङ्गा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च नर्मदा। सा चन्द्रभागा वरुणा त्वसी नदी कुर्वन्तु वः पूर्णमनोरथं सदा। तुङ्गप्रभासो गुरुचक्रपुष्करं गया विमुक्ता बदरीवटेश्वरः। केदारपम्पासरश्च नैमिषं कुर्वन्तु वः पूर्णमनोरथं सदा। शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनं। सम्पूर्णकुम्भः सुहृतो हुताशनः कुर्वन्तु वः पूर्णमनोरथं सदा। प्रयाणकाले यदि वा सुमङ्गले प्रभातकाले च नृपाभिषेचने। धर्मार्थकामाय जयाय भाषितं व्यासेन कुर्यात् मनोरथं हि तत्। इति व्यासकृतं मङ्गलस्तोत्रं सम्पूर्णम्। महर्षि वेदव्यास के सिद्ध स्तोत्र की ऊर्जा अब आपके आभा मंडल में स्थापित हो चुकी है। यह आपके आज के दिन को निर्विघ्न और सफल बनाएगी। किंतु एक सत्य सदैव याद रखें, स्तोत्र और पाठ आपको दिन प्रतिदिन की ऊर्जा और कवच देते हैं। लेकिन यदि आपके जीवन में असफलता एक पैटर्न बन चुकी है, यानी हर काम बनते बनते इन वक्त पर बिगड़ जाता है, तो यह आपकी जन्म पत्रिका में बैठे मारक ग्रहों और किसी गहरे बंधन दोष का संकेत है। ऐसे मूल दोषों को सिर्फ सुनकर नहीं काटा जा सकता। उनके लिए आपकी कुंडली के अनुसार सटीक कर्म और मारक उपायों की आवश्यकता होती है। अपने जीवन की सटीक दिशा और अपनी जन्म पत्रिका के विश्लेषण के लिए एक बार स्क्रीन पर दिए गए नंबर पर संपर्क अवश्य कीजिए। आज का यह मंगल स्तोत्र आपके हर संकल्प को सिद्ध करे। कमेंट में सर्व मंगल मांगल्य लिखकर अपनी ऊर्जा को इस अनुष्ठान के साथ अवश्य जोड़ें। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।